श्री त्रिपुर सुंदरी स्तोत्रम् श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलजाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधारां शुभां पञ्चब्रह्ममयी वन्दे देवीं त्रिपुरसुन्दरीं खट्कुण्डरीकनिलयां खडाननसुतामिमां खट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बां मातृसुतां मृणां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्ट ऐश्वर्यप्रदाम् अम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदां विभूषितां काञ्चीपुरीश्वरी वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलजाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधारां शुभां पञ्चब्रह्ममयी वन्दे देवीं त्रिपुरसुन्दरीं खट्कुण्डरीकनिलयां खडाननसुतामिमां खट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बां मातृसुतां मृणां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्ट ऐश्वर्यप्रदाम् अम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदां विभूषितां काञ्चीपुरीश्वरी वन्दे देवीं त्रिपुरसुन्दरीं इति श्री त्रिपुरसुन्दरी स्तोत्रं सम्पूर्णम्।